व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंसभप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। अलोन्त्यात् पूर्व उपधा इति सूत्रस्य व्याख्यानं प्रचलति। यस्तरेः एतस्य परिचयः एव सञ्जातः। अथ च किमिदम् अलग्रहणम् अन्त्यविशेषणम् अस्ति न वा इति विचारः आसीत्। अत्र किम् इदम् अलग्रहणम् अन्त्यविशेषणम् इति जिज्ञासैव कथं सञ्जाता इति तावत् विचार्यते। यतो हि सूत्रं तु स्पष्टं वर्तते। अलः इति पंचम्यन्तं पदम्, अन्त्यात् इत्यपि पंचम्यन्तं पदम्, पूर्व इति प्रथमान्तं पदम्, उपधा इत्यपि प्रथमान्तं पदम्। तेन अन्त्यात् अलः पूर्वः उपधा भवति एवं रूपेण सूत्रार्थः स्वयमेव संपद्यते। पुनः कथम एषा जिज्ञासा समुत्पन्ना यत् किमिदम् अलग्रहणम् अन्त्यविशेषणम्, तस्य किं तात्पर्यम्? एतस्मिन् विषये तत्र कैयटः कथयति, प्रथमा पंचमी वा इति संदेहात् प्रश्नः। अलः इति प्रथमान्तं पदं वर्तते, पंचम्यन्तं पदं वा वर्तते इति संदेहः केषुचित् भवितुमर्हति। तं संदेहं पूर्वपक्षत्वेन आदाय इयं जिज्ञासा वर्तते यत् अलग्रहणम् अन्त्यविशेषणम् अस्ति न वा अस्ति इति प्रश्नः भवति। तत्र भाष्यकारः तस्मिन् पक्षे कथयति एवं भवितुमर्हति। अर्थात् यदा प्रथमा क्रियते तो प्रथमा विभक्तिः प्रेते सति संदेहार्थं तत्र अल इत्येकवचनं वक्तव्यं भवति। अन्त्यात् इति यत् पंचमी सामर्थ्यात् अलः इत्यपि पंचम्यन्तत्वं भवेत्। यतो हि यल्लिङ्गकं यद्वचनकं यद्विभक्तिकं तत्र विशेष्यं भवति, तल्लिङ्गकं तद्वचनकं तद्विभक्तिकं तत्र विशेषणं भवति इति रीत्या अलः इत्यस्य प्रथमान्तत्वेपि अन्त्यात् इति विशेषणस्य सत्वात् अत्रापि पंचम्यन्ततः स्वयमेव सिद्ध्येत् इति कृत्वा एवं भवितुमर्हति इति वचनं वर्तते। एतस्मिन् विषये तत्र विचारः भवति चेत् अल इति अन्त्यस्य विशेषणं भवति तर्हि उपधा संज्ञायाम् अलग्रहणम् अन्त्यनिर्देशश्चेत् संघात प्रतिषेधः। अर्थात् उपधा संज्ञा विषये अलग्रहणम् अन्त्यनिर्देशः अर्थात् अन्त्यः अलः उपधा एवं रूपेण कश्चन विचारः चेत् स्यात् तर्हि किं भवेत्? संघातस्य प्रतिषेधः करणीयः। यत् समुदायस्य तत्र उपधा संज्ञा न भवति इत्यर्थः। कथम उपधा संज्ञा तथा भवितुमर्हेत्? उच्यते उपधा संज्ञायाम् अलग्रहणम् अन्त्यनिर्देशश्चेत् संघातस्य प्रतिषेधः वक्तव्यः।
संघातस्य उपधा संज्ञा प्राप्नोति। कथं प्राप्नोति तावत् यदा अत्र उच्यते तत्र को दोषः भवतु नाम संघातस्य उपधा संज्ञा। तो शास इदं हलोः शिष्टः शिष्टवान् संघातस्य इत्थं प्राप्नोति। अत्र अन्त्य निर्देशः इत्यत्र निर्देश इति पदस्य कः अर्थः? तत्र उच्यते निर्देश्यते अविधीयते अनेन इति निर्देशः। अत्र निर्दिश्यते अविधीयते अविधीयते अर्थात येन कथनं भवति। तो अत्र यद्यन्तः प्रत्यायते इत्यर्थः। अन्त्यः तत्र प्रत्यायते अन्त्य निर्देश इति कथनेन अन्त्यस्य ग्रहणं भवति। तो अन्त्यात् पूर्वं यथा अत्र शास् इदं हलोः इत्यत्र उच्यते शास् तत्र उपधाभूत शासः उपधाभूतस्य तत्र इत भवति। तो अंगि हलि च परे अत्र किं स्यात् अन्त्य अल् भवति सकारः तस्मात् पूर्वः भवति तत्र सकारोत्तर अकार इति समुदायः। तस्य श इति समुदायस्य अत्र इत्थं प्राप्नुयात् अतएव तत्र निषेधः करणीयः। श इति समुदायस्य तत्र भवेत्। यदा उच्यते यदि पुनः अल अन्त्यात् इत्युच्यते अर्थात् अलः अन्त्यात् पूर्वः उपधा भवति। यदा इत्थम् उच्यते तर्हि किं स्यात्? अर्थात पूर्वम अन्त्यात् हलः इति रूपम इति स्वरूपम आसीत्। अन्त्यात् इति विशेषणम् अन्त्यात् हलः। अत्र तु अल अन्त्यात् अलः अन्त्यात् इति रूपेण यदा स्वीक्रियते तो अत्रापि अल ग्रहण सामर्थ्यात् तत्र संख्या विवक्षते। तो तेन अत्र किं स्यात् अल समुदायस्य चेत् संगित्वं स्यात् तर्हि गुणस्य प्राप्तिरेव नास्ति यथा पिव इत्यत्र। अतः अत्र कश्चन दोषः दत्तः वर्तते। भाष्यकारः अत्र कथयति अलः अन्त्यात् यदा इत्थम् उच्यते तर्हि एवमपि अन्त्य अविशेषतः भवति अर्थात अन्त्यः विशेषितः न भवति इत्यर्थः। तत्र को दोषः? संघात अपि पूर्वस्य उपधा संज्ञा प्रसज्येत। अर्थात यह अन्त्यः अल वर्तते अल रूपः यह अन्त्यः वर्तते तस्मात् यह पूर्वस्य उपधा संज्ञा का भवति। तो अत्रापि किमपि समाधानं न भवति संघातस्यैव अत्रापि उपधा संज्ञा प्राप्नोति। तत्र कः दोषः? शास् इदं हलोः इत्यत्र शकारस्य इत्थं प्रसज्येत। अपि च सूत्रस्य स्वरूपम् अपि भिन्नं स्यात्। अलोन्त्यात् पूर्व उपधा इति सूत्रं वर्तते तदा अलन्त्यात् पूर्व उपधा इति स्वरूपं स्यात्। अतः सूत्र भेदोपि भवति। अलन्त्यात् पूर्व उपधा इति सूत्रं स्यात्। तर्हि किं करणीयम्? तदा उच्यते यथा न्यासमेव अस्तु। अर्थात अलोन्त्यात् पूर्व उपधा इति यत् सूत्रस्य रूपं वर्तते तदेव सूत्रम् अत्रापि स्वीकरणीयम्। अलन्त्यात् पूर्व उपधा इति न स्वीकरणीयम्। चेत् तत्र उच्यते तथा स्वीकारे उपधा संज्ञाम् अलग्रहणम् अन्त्य निर्देशस्य संघातस्य प्रतिषेधः। एतस्य समाधानं कथं स्यात्? भाष्यकारः कथयति अत्र दोषः नास्ति। कथम्? अन्त्यविज्ञानात् सिद्धम्।
अलोन्त्यात् पूर्वविधा यत्र अन्त्य इति ग्रहणं वर्तते तो अन्त्यस्य विज्ञानात् अत्र सिद्धं भवति। कथं सिद्धं भवति? तो अलोन्त्यस्य विधयः भवन्ति इति अन्त्यस्य भविष्यति। यतोहि अलः अन्त्यस्य विधयः भवन्ति, यः अन्त्यः अल् तस्य विधयः भवन्ति, तो अत्रापि अन्त्यस्य भविष्यति। अर्थात उबधायाः अत्र षष्ठ्यन्तं वर्तते, षष्ठ्यन्तम् अलम नीयते। उबधायाः अलः एव रूपेण तत्र स्वरूपं भवति। अर्थात उबधा इति षष्ठ्यन्तम् अलुन्त्यात् पूर्व उपधा, तो उबधायाः इति षष्ठ्यन्तम् अलम नीयते। अर्थात तत्र अन्त्यस्य इत्यनेन अन्त्यस्य अलः ग्रहणं भवति इत्यर्थः। एवं तत्र अन्त्यस्य ग्रहण अन्त्यस्य अलः इति ग्रहणं भवति, तेन अलः अन्त्यात् पूर्वं यद् वर्तते तस्य उपधा संज्ञा भवति। तो अत्र अन्त्य विज्ञान सिद्धमिति चेत् तन्न, अर्थात अन्त्य विज्ञान इति यदुच्यते यत् इतः प्राक् अर्थात अन्त्यात् पूर्वं यद् वर्तते तस्य उपधा संज्ञा भवति इत्युच्यते। तत्रापि दोषः कः? अन्त्य विज्ञान से चेत् तन्न किं कारणं? नानर्थके लोन्त्य विधिरनभ्यास विकारे, अर्थात अनर्थके अलोन्त्यस्य विधिर्न भवति इत्येषा परिभाषा कर्तव्या। प्रश्नः भवति किम् अविशेषण अर्थात सर्वत्र इदं अयं नियमः प्रवर्तते? उच्यते नेत्याः अनभ्यास विकारे, अभ्यास विकारान् वर्जयित्वा। अभ्यास विकार विषये तत्र सूत्रं वर्तते भ्रियामित् अर्तिपिपर्त्योश्च। तो भ्रियामित् सूत्रं तत्र भ्री घटकः यः अभ्यासस्य यत्र ऋकारः वर्तते तस्य इत्त्वं भवति, तेन विभर्ति इति रूपं सिद्ध्यति। एवमेव अर्तिपिपर्त्योश्च इति सूत्रं वर्तते। अर्तिपिपर्त्योश्च इति सूत्रमपि तथैव अत्र करोति। सः तत्र यः रि धातु प्री धातु तस्य अभ्यासस्य इकारान्तादेशः करोति, तेन पिपर्ति इति रूपं सिद्ध्यति, इयर्ति इति रूपं सिद्ध्यति। एवं रूपेण तत्र अत्र यतोहि अत्र यत्र कार्यं भवति तत् अनर्थकमेव भवति। अर्हि यदा एतस्य प्रवृत्तिः स्यात् अभ्यास विकार विषयेपि तर्हि एवं भूताः प्रयोगः न सिद्धः स्युः इति कृत्वा अत्र अनभ्यास विकारे इत्युक्तं वर्तते। इत्थम् एतस्याः परिभाषायाः आवश्यकता वर्तते। तो केवलम् अन्त्यस्य न भवति, यतोहि अनर्थके एतस्य अलोन्त्यस्य इति परिभाषा प्रवृत्तिर्नैव जायते इत्यर्थः। तेन यः अन्त्यात् पूर्वः अल् भवति तस्य उपधा संज्ञा वर्तते। साम्प्रतं तत्र प्रसंगात् यतोहि इयं परिभाषा अत्र उदाहृता वर्तते नानर्थके लोन्त्य विधिरनभ्यास विकारे, तर्हि एतस्याः परिभाषाः अपि विचारः करणीयः इति कृत्वा अत्र एतस्याः परिभाषायाः प्रयोजन विषये चिन्तनं भवति। कानि एतस्याः परिभाषायाः प्रयोजनानि इति पदेन भाष्यकारः तत्र वार्तिक माध्यमेन प्रयोजन विषये तत्र प्रयोजनं चर्चा तत्र कथयति। प्रयोजनम् अव्यक्तानुकरणस्यात् इतौ, अव्यक्तानुकरणस्यात् इतौ अत्र पररूपादिकार्यं भवति। तो अत्र अन्त्यस्य प्राप्नोति, यतोहि आत इतौ इति उक्तं वर्तते, किन्तु अत्र आतः इति षष्ठ्यन्तस्य सत्त्वात् तत्र अलोन्त्यस्य सूत्रस्य प्रवृत्तिः स्यात्। तेन अत्र तकारस्य तत्र यः अन्त्यः वर्तते तत्र पररूपस्य प्रसक्तिः स्यात्।
तत्र अनर्थके लोन्तविरभ्यास विकारे इति परिभाषया तस्य निषेधात् अत्र तथा न भवति। एवं रूपेण एतत् प्रयोजनं तत्र दत्तम्। भाष्यकारः कथयति यत् अव्यक्तानुकरणे स्यात् इतौ यद् वर्तते यस्य प्रयोजनं भवता दत्तं वर्तते तन्न समीचीनम्। एतत् प्रयोजनमेव न भवितुमर्हति। कथम्? आचार्य प्रवृत्तिर्ज्ञापयति न अन्त्यस्य पररूपं भवति, अर्थात अन्त्यस्य पररूपस्य प्राप्तिर् कदाचित् भवत्येव नहि कदापि। प्रमाणं किम्? कथम् अन्त्यस्य पररूप न भवति? तत्रोच्यते नामृडितस्य अन्त्यस्य तु वा। अत्र आम्रेडितस्य न भवति, अन्तस्य तु विकल्पेन भवति चेत् तत्र पररूपस्य प्रसक्तिः तत्र अन्ते भवति, तर्हि स्वयमेव अन्ते स्यात्। अत्र नामृडितस्य अन्त्यस्य तु वा इत्यत्र अन्तस्य ग्रहणं कथं भगवता पाणिनिना कृतं वर्तते। अनेन ज्ञायते यत् अन्त्यस्य तत्र पररूपं न भवति इति। अपि च तत्र अन्यत् प्रयोजनं दीयते घ्वसोरेदाभ्यासलोपश्च। घ्वसोरेद्धाभ्यासलोपश्च इति विषयेऽपि तथैव चिन्तनं वर्तते। अत्र इदं सूत्रं यद्वर्तते तत् तत्र घुसंज्ञकाः ये धातवः यः अस धातुः वर्तते तत्र हि परे एत्वं भवति। अत्र एत्वं भवति अनेन सूत्रेण और अभ्यासस्य च लोपः भवति। अर्थात घुसंज्ञकः यः धातुः अस धातुः अनयोः इत्वं भवति, हि इति परे अथ च अभ्यासस्य लोपः भवति। तो अनेन सूत्रेण अत्र किं स्यात् चेत् अत्र अन्त्यस्य कार्यं स्यात्, तर्हि अत्र रूपाणि न सिद्धानि स्युः। अतएव अनर्थके लोन्तविरभ्यास विकारे इत्यनेन निषेधात् तत्र अन्तस्य कार्यं नैव जायते। एवमेव तत्र भाष्यकारः कथयति एतदपि प्रयोजनं न भवितुमर्हति। एतदपि प्रयोजनं नास्ति। पुनर्लोपवचन सामर्थ्यात् सर्वस्य भविष्यति। अर्थात अभ्यास लोपश्च इति यदुच्यते तर्हि पुनर्लोपवचनात् स्वचन सामर्थ्यात् सर्वस्य तत्कार्यं भवति। अतः तत्र दोषः नास्ति। एवं ये दोषाः अत्र दत्ताः तेषां समेषां तत्र समाधानं भगवता भाष्यकारेण कृतं। पुनः तत्र कश्चन एकदेशी तत्र चिन्तयति अथवा शीतलोपः करिष्यते स शीत सर्वसित सर्वादेशः भविष्यति। तत्र चिन्तनं भवति स तर्हि शकारः कर्तव्यः, अर्थात भिन्नतया शकारः करणीयः स्यात्, येन शित्वा सर्वादेशः स्यात्। उच्यते न कर्तव्यः, क्रियते न्यास एव द्विशकारकः निर्देशः। कुत्र द्विशकारकः निर्देशः? घ्वसोरेदाभ्यास लोपश्च इति सूत्रेण अभ्यासस्य अन्त्यस्य लोपः न भवति अलोन्तस्य इति सहकारेण, अपितु संपूर्णस्य अभ्यासस्य लोपः भवति। कथम् अभ्यासस्य लोपः संपूर्णः? यतो लोपस्य इत्यत्र द्विशकारकः निर्देशः, अत्र लोपः शीत भवति। तो शीत सर्वस्य इत्यनेन लोपस्य लोपरूपस्य आदेशस्य प्रवृत्ति संपूर्णेपि उद्देश्ये भवति, संपूर्णस्य उद्देश्यस्य लोपः भवति, अभ्यासस्य लोपः भवति। एवं रूपः तत्र एतस्य
प्रयोजन विशेषा दातुं शक्यते। अत्र भाष्यकारोऽपि स्वयमेव तत्र प्रयोजन विषये वार्तिकं प्रस्तौति। आपि लोपो को नचि इति वार्तिकं वर्तते। अर्थात सूत्रम वर्तते हलिलोपः। तो हलादौ विभक्तौ परे आपि अर्थात टापि परे तत्र लोपः भवति। अत्र लोपः अकः अनचि, अनचि परे अत्र अकः लोपः भवति एवं रूपेण उक्तं वर्तते। अनेन तत्र कार्यं स्यात् एतत् सूत्रम् अनावश्यकम् इति मत्वा कस्यचित् अयं दोषः तत्र दत्तः वर्तते। तदेव आदाय कथयति तिष्ठति सूत्रम्। अर्थात लक्ष्य लक्षण भावस्य अविवक्षितत्वात् तिष्ठत् सूत्रम् इति न कृतम्। अत्र तिष्ठत् सूत्रम् इति न कृतम्, तिष्ठत् सूत्रम् इति लिखितं वर्तते। एतस्य किं तात्पर्यं वर्तते? तिष्ठति सूत्रम् इत्यस्य सूत्रम् अत्र सुरक्षितं वर्तते, तस्य प्रत्याख्यानं नास्ति इत्यर्थः इति विचारः तत्र भवति। तत्र अनचि इत्यनेन कस्य ज्ञानं भवति? यतः लोपः अनचि, तो अनचि इति पदेन अच भिन्नस्य वर्णस्य, अच भिन्नाः वर्णाः के सन्ति? हल वर्णाः। तो आपि अनचि अर्थात हलि परे लो अकः लोपः, अकः इत्यस्य लोपः भवति इत्यर्थः इति सूत्रार्थः निष्पद्यते। तो एवं आपि अतएव तत्र अग्रे प्रतिपादयति आपि हलि लोपः इति अन्त्यस्य प्राप्नोति। अत्रापि आपि परे हलि परे यह लोपः भवति स अन्त्यस्य प्राप्नोति, किन्तु नानर्थके लोन्त्यभिधानाभ्यास विकारे इत्यनेन निषेधात् अत्र अन्त्यस्य न भवति इत्यर्थः। भाष्यकारः कथयति यत् प्रयोजनं भवता दत्तं तदपि न समीचीनम्, एतदपि नास्ति प्रयोजनम्, अनएव लोपं वक्ष्यामि। अर्थात तत्र अन इति रूपं भव, अन इति आदेशः भवति इदम् इत्यस्य स्थाने। यथा इदम् इति शब्दः तादिनाम इत्यनेन अत्वैव तु गुणेति प्ररूपे ईदो इति भागस्य अनाप्यकः इत्यनेन अन इति आदेशः भवति। तो अन इति आदेशः स्यात् तर्हि हलिलोप अत्र, तो तेन अत्र तत्र आभ्याम इत्यादिषु स्थलेषु तत्र अत्वम् अन इति स्यात्। अन स्यात् हलिलोपः इत्यनेन नकारस्य लोपः स्यात्। तत्र अभ्याम इति भवति। अत्र अतोगुण पर रूपे इति कृते अभ्याम इति भवति, सुच्यति दीर्घे सति आभ्याम भवति। एवं रूपेण कश्चन प्रयोग विचारः अनेन विहितः वर्तते। तेन अनर्थके लोन्त्यभिधानाभ्यास विकारे इत्यस्य प्रवृत्तेः सत्वात् अत्र यः दोषः दत्तः सः दोषः न भवति। अतएव भाष्यकारः कथयति एतद् नास्ति प्रयोजनम्, अन एव लोपं वक्ष्यामि। तत्र प्रश्नः भवति तर्हि सूत्रे अनाग्रहणं करणीयं भवेत्, तद् अनाग्रहणं कर्तव्यम्। भाष्यकारः कथयति प्रकृतम् अनुवर्तते, अर्थात प्रकरण प्राप्तात् सूत्रात् तस्य अनुवृत्तिर्भवति। प्रश्नः भवति क्व प्रकृतम्, अर्थात प्रकरण प्राप्तं सूत्रं किमस्ति यस्मात् अनः इत्यस्य अनुवृत्तिर्स्यात् उच्यते अनाप्यकः इति। अर्थात अनाप्यकः इति सूत्रं वर्तते, तस्मात् अन इत्यस्य अनुवृत्तिर्भवति। तत्र पुनः प्रश्नः भवति अनाप्यकः इत्यत्र अन प्रथमान्तं पदम्, अत्र तु षष्ठ्यन्तं पदम्, उभयोः सम्बन्धः कथं स्यात्? अर्थात विशेष विशेषणात्मकः सम्बन्धः कथं भवितुमर्हति? तत्र तद्वै प्रथमादिष्टं षष्ठीनिर्दिष्टेन च इह अर्थः।
अत्र षष्ठी निश्चयेन अर्थः प्रयोजनं वर्तते। उच्यते हल इत्येषा सप्तमी, अन इति प्रथमान्तं पदम्। तो अन इति प्रथमायां षष्ठीं प्रकल्पयिष्यति सप्तमी होती। यदा तस्मिन् निष्ठे पूर्वस्य इत्यस्य प्रवृत्तिः स्यात्, तेन सप्तम्यन्त पदाभ्योहित पूर्वत्व विशिष्टस्य अनः इत्यस्य एवं रूपेण अत्र षष्ठी स्यात्, तर्हि न कश्चन दोषः। अत्र एवं अत्र प्रयोजनं दर्शितम्। अपरं प्रयोजनं दर्शयति अत्र लोपोऽभ्यासस्य अन्त्यस्य प्राप्नोति। अभ्यासस्य लोपयित अभ्यासस्य अन्त्यस्य प्राप्नोति। अनेन सूत्रेण यत्र अत्र लोपाभ्यासस्य सूत्रेण यत्र अभ्यासस्य लोपस्य चर्चा वर्तते, तदापि उच्यते नानर्थकलोऽन्तविधिः इति दोषः न भविष्यति, अर्थात अनेन अन्त्यस्य लोपः न भविष्यति। भाष्यकारः कथयति एतदपि प्रयोजनं नास्ति। कथम्? अत्र ग्रहण सामर्थ्यात् सर्वस्य भविष्यति, अंतग्रहणता सर्वस्वयमेव भविष्यति, अत्र आवश्यकता तस्य नास्ति। तर्हि पुनः अत्र प्रश्नः भवति, अस्ति अन्यत् अत्र ग्रहणस्य प्रयोजनम्, अर्थात अत्र ग्रहणस्य प्रयोजनम् अत्र एवं नास्ति यत् सर्वस्य तस्य प्रसक्तिः स्यात्, अन्यत्र तस्य प्रयोजनं वर्तते। कुत्र वर्तते? किं प्रयोजनमस्ति? भाष्यकारः कथयति सन्नधिकारः अपेक्षते इह मा भूत् दधौ तदौ, अर्थात सन प्रत्ययस्य अधिकारः। तो सन्नन्त विषये वेतेषां सूत्राणां प्रवृत्तिर्भवति। अत्र सन प्रत्ययः नास्ति। चेत् अत्र सन अधिकारः न क्रियेत तर्हि दधौ मधौ दधौ दधौ ददौ इत्यत्रापि स्यात्। अंतरेणापि अत्र ग्रहणं सन्नधिकारम् अपेक्षिष्यामहे, तदा उच्यते अर्थात अत्र ग्रहणं विनापि सन अधिकारं तत्र अस्माभिः अपेक्षते, अपेक्षिष्यामहे। अथ च सन तर्हि सकारादिः अपेक्षते। सन अत्र सन प्रत्ययः तत्र सकारादिः अपेक्षते एवं तात्पर्यं वर्तते, अर्थात सत्यस्य सकारादित्वेन एव ग्रहणं भवति। तेन सकारान्तौ सकारातौ इति सकारादौ सनि परे एवं रूपेण अर्थः भवति। तेन किम् आयाति? इह मा भूत् जिज्ञापयिष्यति इति, अत्रापि सन् वर्तते। अत्रापि सकारादिः सन् नास्ति, अत्र शकारादिः सन् भवति, तस्य षत्वं भवति। अतएव उच्यते सनि सकारादौ इति। इह मा भूत्, यत् अत्र न भवति, तत्कार्यम् अत्र न प्रवर्तते। यतोहि अत्र किं भवति? तस्य षत्वं जायते, तेन सकारादित्वं तस्य खण्ड्यते। उच्यते अत्रापि अंतरेणापि अत्र ग्रहणं सनं सकारादिम् अपेक्षिष्यामहे, तत्र उच्यते अत्र ग्रहणस्य प्रयोजनम् अत्रापि नास्ति। अत्र ग्रहणं विनापि सर्वं सकारादिकम् अपेक्षिष्यामहे, संपूर्णं सकारादिकं तत्र अस्माभिः अपेक्षते इत्यर्थः। तत्र उच्यते प्रकृतयः तर्हि अपेक्षन्ते, अर्थात प्रकृतयः तत्र अपेक्षिताः भवन्ति। एतासां प्रकृतीनां लोपो यथा स्यात्, प्रकृतीनां लोपः भवतु। इह मा भूत् यक्षति पिपक्षति, अत्र प्रकृतीनां लोपः न भवेत् इति कृत्वा प्रकृत्या तर्हि अपेक्षते तेषां एतासां प्रकृतीनां लोपः यथा स्यात् एवं रूपेण चिन्तितं। तत्र अत्र इह मा भूत् यक्षति पिपक्षति, अत्र यस् धातुः यक्षति, पच धातुः पिपक्षति इति रूपं वर्तते। अंतरेणापि अत्र ग्रहणम् एताः प्रकृतिः अपेक्षिष्यामहे, पुनः कथ्यते अर्थात अत्र ग्रहणं विनापि एताः प्रकृतिः अपेक्षिष्यामहे, अर्थात एतेषां प्रकृतीनाम् अपेक्षा भवति। विषयस्तर्हि अपेक्षते, अर्थात विषयस्यापि अपेक्षा भवति।
मुचो कर्मकस्य गुणो वा भवति। अकर्मकः यः मुच धातुः तस्य गुणः भवति, किन्तु इयम् अभूत् मुमुक्षति गाम् इत्यत्र अत्र गुणः न भवति। तो अत्र आवश्यकता तस्य भवति। उच्यते अंतरेणापि अत्र ग्रहणम् एतं विषयम् अपेक्षिष्यामहे, अर्थात अत्र ग्रहणं विनापि एतं विषयम् अपेक्षिष्यामहे, तस्य विषयस्य अपेक्षा भविष्यति। कथम्? अकर्मकस्य इत्युच्यते, अत्र मुचो कर्मकस्य गुणो वा इति सूत्रमस्ति। तो अत्र अकर्मकस्य इत्युच्यते, तेन यत्र अयं मुचिः अकर्मकः तत्रैव भविष्यति। यस्मिन् स्थले यस्मिन् सूत्र विषये अयं मुचिः अर्थात मुच धातुः कर्मकः भवति तत्रैव तस्य प्रवृत्ति जायते। तस्मान्नार्थः अनया परिभाषया नानार्थकोलन्त्य विधिः, फलतः नानार्थकोलन्त्य विधिरभ्यास विकारे इति परिभाषायाः आवश्यकतैव नास्ति। तां विनापि कार्यं स्यात् इत्यर्थः। अत्र विचारः भवति किञ्चित् अन्यत्। अलोन्त्यात् पूर्वो अलुपधेयति, अत्र अलोन्त्यात् पूर्वधा इति यत् सूत्रं वर्तते तस्य अर्थः एवं करणीयः। अन्त्यादलः पूर्वो वर्णः अल रूपः उपधा संज्ञा स्यात्, एवं भूतं तत्र अलोन्त्यात् पूर्वधा इस सूत्र से अर्थः करणीयः। तो अयम् अर्थः कथं निष्पद्येत? एतदर्थम् अत्र एतस्य सूत्रस्य भिन्नः न्यासः क्रियते। अलोन्त्यात् पूर्वः अलुपधा, अलोन्त्यात् पूर्वः अलुपधा, अलोन्त्यात् पूर्वो लुपधा, एवं रूपेण सूत्रस्य रूपं स्यात्। किमर्थम् एतस्य रूपम् उच्यते? अर्थात अन्त्यात् अलः पूर्वो वर्णः अल रूपः उपधा संज्ञा स्यात् इति सूत्रार्थः स्यात्। तो अनेन एतस्य स्वरूपम् अत्र पठनीयम्, येन सर्वत्र सामान्य रूपेण तत्र उपधा संज्ञा भाव भवेत्। एवम् अर्थम् एतत् स्वरूपम् एतत् स्वीकरणीयम्। प्रश्नः भवति, अलोन्त्यात् पूर्वो अलुपधा इति सूत्रस्य स्वरूपं किं स्वीकरणीयं? तस्य प्रयोग सिद्धि अथवा न स्वीकरणीयं? तत्तर्हि वक्तव्यम् इति भाष्यकारस्य प्रश्नः। तत्रैव समाधानं भवति, न वक्तव्यम्, अर्थात् तस्य कथनस्य आवश्यकता एव नास्ति। कथम्? अवचनात् लोक विज्ञानः सिद्धम्, अर्थात वचनं विनैव लोक व्यवहारेणैव तत्सिद्धं भवितुमर्हति। तद्यथा लोके अमेषां ब्राह्मणानाम् अन्त्यात् पूर्वः आनीयताम् इत्युच्यते, यथा जातीयकः अन्त्यः तथा जातीयकः अन्त्यात् पूर्वः आनीयते। अर्थात लोके नैव एतस्य सिद्धिः जायते। यथा तत्र वचनं विनापि लोक विज्ञानात् एव सिद्धं भवति, यथा लोके अमेषां ब्राह्मणानाम्, अमेषाम् एतेषां स्थितानां ब्राह्मणानाम् अन्त्यात् पूर्वः आनीयताम्, यः सर्वथा पंक्तेः अन्त्यः भवति, तस्मात् यः पूर्वः सः आनीयते। एवं यथा जातीयकः अन्त्यः तथा जातीयकः अन्त्यात् पूर्वः आनीयते। तो एवमपि अलोन्त्यात् पूर्व उपधा इत्यत्र अलोन्त्यात् पूर्वो लुपधा इति न्यासः नैव करणीयः। एतस्य न्यासस्य विनापि तत्र अलमात्रस्यैव तत्र उपधा संज्ञा भवति, तस्यैव च तत्र लोपः जायते। तो अवचनात् लोक विज्ञानात्, तो लोके लोक दृष्ट्या अमीषां ब्राह्मणानाम् अन्त्यात् पूर्वः आनीयताम् इत्युक्ते यथा जातीयकः अन्त्यः तथा जातीयकः अन्त्यात् पूर्वः आनीयते। यथा तत्र ब्राह्मणः अन्त्यात् पूर्वः आनीयते तो ब्राह्मणः एव आनीयते, कश्चन अन्यः नैव आनीयते। एवम् अत्रापि यथा जातीयकः अन्त्यः वर्णः तथा जातीयकः अन्त्यात् पूर्वः यः वर्णः सः आनीयते, तस्य ग्रहणं भवति, सर्वस्य भवति। एवं रूपेण अलोन्त्यात् पूर्व उपधा
इति सूत्रस्य व्याख्यानं भगवता भाष्यकारेण सम्यक्तया दर्शितम्। अग्रे तस्मिन् निर्दिष्टे पूर्वस्य अथ च तस्माद्वित्रस्य इति सूत्रद्वयस्य सहैव व्याख्यानं भगवता भाष्यकारेण कृतं वर्तते। तस्मिन् निर्दिष्टे पूर्वस्य इति सूत्रविषये तत्र सिद्धान्तकौमुद्यां टीकाकारैः कथं तत्र चिन्तितं तस्मिन् विषये किञ्चित् उच्यते। अत्र तस्मिन् इत्यत्र अधिकरणे सप्तमी वर्तते, न तु यस्य च भावेन भावलक्षणम् इत्यनेन लक्ष्यलक्षण भावे वर्तते। तत्र कारणं किं वर्तते? यतो हि एषा सप्तमी तत्र कारक सप्तमी वर्तते। चेत् यस्य च भावेन भावलक्षणम् इति सूत्रेण अत्र सप्तमी स्यात् तर्हि उपद्विभक्ते कारक विभक्तिर्बलीसि इति न्यायात् संहितायाम् इति सूत्रे तत्र न्यायात् अत्र प्रवृत्ति तथा न भवितुमर्हेत्। एवं संहिताम् इति सूत्रे अधिकरण विषये तत्र स्वरूपत्रयम् उक्तं वर्तते। अर्थात् तत् अधिकरणं व्यापकं भवति, औपश्लेषिकं भवति, वैषयिकं भवति। किन्तु अत्र शब्दस्य च शब्देन सह कः अभिसम्बन्धः स्यात्? तत्र उपश्लेषात् अन्यत्। अस्माद् हेतोः अत्र अत्र या सप्तमी वर्तते स औपश्लेषिका सप्तमी वर्तते। तो इको इत्यत्रापि अचि इत्यत्र या सप्तमी स औपश्लेषिका सप्तमी इत्येव भवति। अत्र सति सप्तमी नास्ति। चेत् सति सप्तमी यत्र स्यात् तर्हि अत्र कर्तृकर्मणोः कृति इत्यत्र कृतिः कृष्णस्य कर्ता कृष्णः जगतः इत्यादौ कर्तृकर्मणोः कृति इत्यनेनैव षष्ठी स्यात्। कर्तृकर्मणोः इति अत्र सति सप्तमी वर्तते इति सूत्रमपि अत्र प्रमाणं वर्तते। अन्यथा किं स्यात्? तत्र सप्तमी वर्तते, तस्मिन्निति इत्यत्र तु औपश्लेषिकारण सप्तमी वर्तते। अत्र उभय प्राप्तौ कर्मणि इति सूत्रमपि तत्र औपश्लेष सप्तम्यधिकरण विषये प्रमाणं वर्तते। अन्यथा किं स्यात्? तस्मिन् इत्यस्य सत् सप्तम्यामपि प्रवृत्तौ कृदन्त तदाद्यव्यवहित पूर्वत्वस्यैव एकदा कर्तृकर्मवाचकोः पदयोः असंभवेन षष्ठ्या उभयत्र प्राप्त्यभावात् उभय प्राप्ति इति सूत्रस्य वैयर्थता सिद्ध्यति। कारणं किमस्ति? यत्र तस्मिन् यतो हि कर्तृकर्मणोः कृति इत्यस्य अनुवृत्तिर्भवति। तेन सप्तमी यदा उच्यते तत्र कृदन्त तदाद्यव्यवहित पूर्वत्वस्यैव तत्र एकदा कर्तृकर्मवाचक पदयोः तत्र एकदा एकालावच्छेदेन न भवितुमर्हति। षष्ठ्या उभयत्र तत्र येन अथ फलतः अत्र षष्ठ्या उभयत्र प्राप्तिः न स्यात्। यदा प्राप्तिः न स्यात् तदा उभय प्राप्तौ कर्मणि इति सूत्रस्य तत्र वैयर्थता सिद्ध्येत। अतः तस्मिन् इत्यस्य सप्तमी स उपश्लेषिका सप्तमी एव स्वीकरणीया। तस्मिन्निति निर्दिष्टे इति पदं वर्तते। तो निष्ठे इत्यनेन सामानाधिकरण्येन अन्वया एव अत्र तस्मिन् इत्यत्र सप्तमी विभक्ति वर्तते। अत्र निरशब्दस्य तत्र अव्यवधानमर्थः दिशधातोः उच्चारणार्थः भवति। निर इति तत्र निर्दिष्टार्थः नैरन्तर्यार्थः। तेन अत्र निश्चयति अत्र तत्र दिशे उच्चारणार्थः यः अक्तः प्रत्ययः वर्तते तस्य कर्म अर्थः भवति। तो तस्मिन् इत्यस्य औपश्लेषिकाधिकरण सप्तम्यन्त पद विषये एवं रूपेण विषय सप्तमी वर्तते। तो विपर्यासक इति शब्द बलात् सप्तम्यन्त पदार्थे
तस्य अर्थः भवति। तस्मिन् इति सप्तम्यन्त पदार्थ इत्यर्थः भवति इति करणात् औपश्लेषिकाधिकरण सप्तमी अत्र वर्तते एव। तेन औपश्लेषिकाधिकरण सप्तम्यन्त पदस्य अर्थे अव्यवधानेन उच्चरिते पूर्वस्य कार्यं कर्तव्यम् इत्येवम् एतस्य सूत्रस्य अर्थः प्रतिफलति। अत्र निर्दिष्टे इति पूर्वस्य इति पदद्वयम् उपतिष्ठते। अत्र पूर्वस्य इत्याकांक्षाया सप्तम्यन्त पदापेक्षिता अत्र जायते। एवं रूपेण अत्र कश्चन विचारः संक्षेपेण तत्र अस्माभिः उक्तः। एवं तस्माद् इत्यत्रापि अत्र तत्पदस्य पंचम्यन्त पदम अर्थः भवति। तस्मात् इति अनुकरणं चेदुच्यते तर्हि तिङ् सूत्रेषु भाष्यकृता एतस्य प्रवृत्तत्वात् अत्र पंचमी अन्याराधित इति सूत्रेण अत्र दिग्योग लक्षणा अत्र पंचमी वर्तते। अथ च अवध्यत्यार्थिका भवति। तस्मात् एतवधिकार परस्य एवं रूपेण जायते। अब अत्रापि उपविभक्ते कार्यविभक्तिर्बलिसित न्यायात् अपादाने पंचमी अस्तु इति न वक्तुं शक्यते। यतः पंचम्यन्त पद घटित सूत्र विषये अपादानार्थक विभक्तेः असंभवासा न भवितुमर्हति। नापि यत्र ल्यब लोपे पंचमी अत्रै भाष्ये अतिङ्गः पूर्वस्य अतिङ्गः परस्य इति संदेहः इति तत्र भाष्ये उल्लिखितं वर्तते। तेन दिग्योग लक्षणा एव पंचमी अत्र स्वीकरणीया भवति। एवं भूतः कश्चन विचारः अत्र समागतः। पूर्वं सिद्धान्त कौमुदी टीकासु तत्र यद्यपि अपरूप विचारः तत्र वर्तते, किन्तु केवलं सूत्र परिचयाय एव सः विचारः अस्माभिः स्वीकृतः। अनन्तरं यतोहि अस्माकम् उद्देश्यं भाष्य व्याख्यानं वर्तते कृत्वा भाष्य विषये किञ्चित् विचार्यते। तो तस्मिन् दृष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सूत्रद्वयमादाय एव अत्र भाष्यं प्रवृत्तं वर्तते। पूर्वमेव प्रश्नः भवति किम् उदाहरणम्, अनयोः सूत्रयोः किम् उदाहरणं भवति। तो हि अत्र पश्यन्तु तावत् तस्मिन् इति पदं वर्तते। एवं तस्मादिति अत्रापि इति पदं वर्तते। तो इति करणस्य तत्र अनेन तत्र इति करणात् तस्मिन् इति तस्मात् इति अत्र अनुकरण शब्दत्वम् आयाति। यथा गौरित्यम् आह इति गौ इति तत्र स्वरूप पदार्थकस्य स्वरूपं भवति। तो तेन स्वरूप पदार्थकत्वेन व्यवस्थापकत्वात् तथा दर्शनाच्च तथा प्रश्नः भवति। अतः एव अत्रापि तथा प्रश्नः भवितुमर्हति। भाष्यकारः समाददाति इह तावत् तस्मिन् दृष्टे पूर्वस्य इति इको इणचि दध्यत्र मद्भत्र। अर्थात् तस्मिन् दृष्टे पूर्वस्य इत्यस्य उदाहरणं भवति इको इणचि इति सूत्रेण सह तत्र दध्यत्र मद्भत्र इत्यत्र यणसन्धिकरणाय एव एतस्य स्वरूपं भवति। अर्थात् अत्र तस्मिन् दृष्टे पूर्वस्य यदि तत्र एकं तत्र नियम विषय विचारणीयं भवति। तत्र परिभाषा विषये तत्र स्वरूपद्वयं भवति। कुत्रचित् सम्पूर्णापि परिभाषार्थः तत्र विधि विषये स्वीक्रियते। कासुचित् परिभाषासु तत्र विधेय स्वरूपं भवति। तद् विधेय स्वरूपमेव तत्र विधि सूत्रैः सह सम्बध्यते। यथा तस्मिन् निष्ठे पूर्वस्य इत्यस्य विधेय स्वरूपं किं वर्तते। निर्दिष्टे पूर्वस्य निर्दिष्टे पूर्वस्य इति तत्र विधेय वाक्यं वर्तते। एवमेव तस्मादित्युत्तरस्य अत्र उत्तरस्य इति विधेय स्वरूपं वर्तते। निर्दिष्टे इत्यस्य तत्रापि अनुवृत्तिर्भवति। अत्र
तस्मादिति निर्दिष्टात् उत्तरस्य निर्दिष्टात् उत्तर अत्र उत्तर यतो हि अत्र तस्मात् निर्दिष्टात् उत्तरस्य इति रूपं स्यात्। निर्दिष्टे इत्यस्य निवृत्तिः भवति तस्य वचन विपरिणामः भवति तेन निर्दिष्टे इत्यस्य स्थाने निर्दिष्टात् विभक्ति विपरिणामः निर्दिष्टात् उत्तरस्य इति रूपं भवति। तो अतः एतस्य विधेय स्वरूपं भवति निर्दिष्टात् पूर्वस्य। तो अत्र इको एणचि इति सूत्रस्य अर्थः भवति अजव्यवहित पूर्वत्व विशिष्टस्य एकः यण् भवति एवं तत्र तस्मादित्युत्तरस्य इत्यपि व्यंत रूप सर्गीय वहिभ्य अपीत अर्थात द्विशब्दात् उपसर्गात् परा यह अपधातु या अपशब्दः तस्य ईत भवति। तो को ईत भवति द्विशब्दात् उत्तरः यः तत्र भवति तस्य अपशब्दः तस्य ईत भवति अपशब्दः भवति तस्य ईत भवति तेन द्वि अप इति द्वीपम अंतर अप इति अंतरीपम समी सम अप इति समीपम एवं रूपेण एतानि उदाहरणानि भवन्ति एतस्य। अत्रापि पंचम्यंत पदाव्यवहित परस्य कार्यं भवति। व्यंत रूप सर्गेभ्यः इत्यत्र पंचम्यन्तं पदं वर्तते द्वि इति अंतर इति उपसर्ग इति तस्मात् परः अपघट्टः अकारः तस्य ईत्वं जायते तेन द्वीपम अंतरीपम समीपम एतानि उदाहरणानि सिद्ध्यन्ति। अग्रे तत्र विचारः भवति अत्र भवतः समाधानं यद् वर्तते तद् भिन्नतया वर्तते। कथं भिन्नतया वर्तते? यतो हि तत्र उदाहरण विषये चिन्तनमासीत्। किम् उदाहरणम्? उदाहरण विषये तत्र चिन्तनं न कृत्वा अत्र एवं रूपेण एतस्य तत्र उदाहरणं तत्र तु दत्तं वर्तते क्योंकि भिन्नतया चिन्तनमपि वर्तते। अतः भाष्यकारः कथयति अन्यथा जातीयकेन शब्दे निर्देशः क्रियते अन्यथा जातीयकः उदाह्रियते। अन्यथा जातीयकेन इत्यस्य तात्पर्यं किं भवति? अन्यथा प्रकारेण अत्र अन्य शब्दात् प्रकार वचने थाल प्रत्ययः तस्मिन् विषये अत्र जातीय प्रत्ययः। तो अतः अन्यथा जाति के अन्यथा प्रकारेण शब्देन निर्देशः क्रियते अर्थात इति शब्दम् आदाय तत्र निर्देशः भवति। अन्यथा जातीयकः उदाह्रियते अर्थात अर्थत्वेन तस्य ग्रहणं भवति। तो अत्र कथम एवं भूतः विचारः अत्र सञ्जातः। तर्हि एतानि उदाहरणानि कथं भवितुमर्हन्ति? किंच अन्यत् उदाहरणम् एतस्य भवितुमर्हति? अत्रोच्यते इह तावत् तस्मिन् नीति निर्दिष्टे पूर्वस्य इति तस्मिन् नणि च युष्माकस्माकौ तस्मादित्यतरस्य। तो तस्मिन् दृष्टे पूर्वस्य तस्मिन् नणि च युष्माकस्माकौ इति उदाहरणं जायते एवं तस्मादित्यतरस्य तस्मात् छसोरः पुंस इति उदाहरणं जायते। एतेषां विवेचनं यतो हि तत्र दीर्घं वर्तते तस्मात् हेतोः अत्रैव विरम्यते। श्वः एतस्मिन् विषये सम्यक्तया विचारः भविष्यति। जयतु संस्कृतं, जयतु भारतम्।